राम हृदय ततो राम स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि यात्मानात्म परात्मनाम आकाशस्य यथा भेदः त्रिविधो दृश्यते महान् जलाशये महाकाशः तदवच्छिन्न एव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यम् एकं पूर्णमथापरम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चिरिः साभास बुद्धेः कर्तृत्वम् अविच्छिन्ने विकारिणे साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिः अविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पतः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साहासस्याहमस्तथा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तथा विद्या स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम् न ज्ञानं न च मोक्षः स्यात् तेषां जन्मशतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठायन त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम्।